कृष्णाय पतये नमो नमः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने व्यासाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अमिताय कृष्णाय नित्याय परमात्मने तदैकरूपरूपाय विष्णवे परमविष्णवे आनन्दं प्रतिष्ठयाः आनन्दसविताय आनन्दो उपामानस्य वाः आनन्दो आनन्दं प्रतिष्ठता यज्ञमयजन्तदेवा स्थानि कर्माणि प्रथमान्यासन् एकदाहं महिमासन्न यत्त्वमिति साक्षात्सन्निदेवः श्री सच्चिदानन्द सद्गुरु साईनाथ महाराज की जय।